ఓం శ్రీ మహాగణాధిపతి నమ శ్రీ గురుభ్యో నమ నమః శ్రీ ధనలక్ష్మి స్తోత్రం ఈ ధనలక్ష్మి స్తోత్రము పేరులోనే ఉంది ధనాన్ని కురిపిస్తుంది కానీ మనము భక్తితో పఠించాలి శ్రద్ధతో పఠించినా విన్నా కూడా లక్ష్మి ప్రసన్నరాలవుతుంది ఏ దేవుడి గురించి ప్రార్థించాలన్నా భక్తి శ్రద్ధ మాత్రం తప్పకుండా ఉండాలి మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను వాటిని విని భగవంతుని కృపకు పాతలగండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ శ్రీధనలక్ష్మి స్తోత్రం శ్రీధనేవము నీలకంఠం మమ ప్రియం కృపయా పార్వతీ ప్రాహ शङ्करं करुणाकरं देवुवाच ब्रूहिवल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रतलनोपायमञ्जसैव धनप्रदं श्रीशिव उवाच पूजयन् उचितं जगदम्बासि तव भूतानुकम्पया ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमम् धनदं श्रद्धादानानां सत्यसुलभकारकम् योगक्षेमकरं सत्यं सत्यमेव वचो पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्तिकोत्तमैः धनलाभो नाशमेति दरिद्रता भूभवां शभावां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणी धन देवी धन दे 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 धनदे दया करे। दानशीले प्रसीद महेशानी प्रसीदमहेशाने यदर्थं प्रार्थयाम्यहम् धरामरप्रिये पुण्ये धन्ये धनद पूजिते। सुधनं धार्मिके देहि यजमानाय सत्परं रम्ये रुद्र प्रिये रूपे, राम रूपे प्रिये। सिखी रामरूपेरतिप्रिये सिखिसखमनोमूर्ते प्रसीदप्रणते मयि आरक्तचरणाम्भोजे सिद्धिसर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमूचारु श्रीहारकुटिलालके मत्ते भगवति मातः हा कलकण्ठरवामृते हासावलोकनैर्दिर्वैर्भक्तचिन्तापहारिके रूपलावण्यतारुण्याकारुण्यगुणभाजने पणत्कङ्कणमञ्जीर्लसल्लीकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालये प्रयच्छयाजमानाय धनं धर्मैकसाधनम् मातस्त्वं मे विलम्बेनादिशस्व जगदम्बिके कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदाभवा पार्वती शिवशङ्करे स्तोत्रं दरिद्रता व्याधिशमनं सुधनप्रदम् श्रीकरे शङ्करे श्रीदे किंकरे किङ्करे पार्वतीशप्रसादेन सुरेश किङ्किरीरितं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवे ध्रुवम् धनदाय नमस्तुभ्यं निधि पद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनदान्यादिसम्पदः इति श्रीधनलक्ष्मीस्तोत्रम् यदक्षरपदभ्रष्टं मात्राहीनन्तु यद्भवेत् तत्सर्वं क्षम्यतां देवी नारायणि नमोऽस्तु ते सर्वं श्रीकृष्णार्पणमस्तु